प्रियाः बालाः नमस्ते। अधुना वयं सारिणी इति संस्कृतपाठ्यपुस्तकस्य द्वितीयं पाठं पठामः। पूर्वस्मिन् पाठे वयं अकारयुक्तानां तथा च आकारयुक्तानां गुणिताक्षराणां विषये ज्ञातवन्तः। अस्मिन् पाठे वयं इकारयुक्तानां गुणिताक्षराणां विषये ज्ञास्यामः। आकाशात् पतितं तोयं यथा गच्छति सागरम्, सर्वदेव नमस्कारः केशवं प्रति गच्छति। इदानीम् उदाहरणं पश्यामः। यथा क इति व्यञ्जन अक्षरम् अस्ति, अनेन सह इ इति स्वर अक्षरस्य योगः भवति, तर्हि कि इति गुणिताक्षरं भवति। एवमेव ख इति व्यञ्जन अक्षरेण सह इ इति स्वरवर्णस्य योगः भवति, तर्हि खि इति भवति। तथैव ग इ गि, घ इ घि, ङ इ ङि। इदानीं कोष्टके प्रदत्तानि कानिचन पदानि पठामः। व इ वि, विमानम्। ग इ गि, गिरिः। त इ ति, तिलकम्। प इ पि, पिकः। बिडालः। शिबिका। शिखा। शिवः। चिबुकम्। निलयः। बालाः, अस्य पाठस्य पूर्वस्मिन् भागे वयम् इकारयुक्तानां गुणिताक्षराणां विषये ज्ञातवन्तः। इदानीम् ईकारयुक्तानां गुणिताक्षराणां विषये ज्ञास्यामः। इदानीम् अस्य उदाहरणं पश्यामः। यथा क इति व्यञ्जन अक्षरम् अस्ति, अनेन सह ई इति स्वर अक्षरस्य योगः भवति, तर्हि की इति भवति। एवमेव ख इत्यनेन सह ई इत्यस्य अक्षरस्य योगः भवति, तर्हि खी इति भवति। ग इत्यनेन व्यञ्जनवर्णेन सह ई इत्यस्य स्वर अक्षरस्य योगः भवति, तर्हि गी इति भवति। तथैव घ ई घी, ङ ई ङी। इदानीं कोष्ठके प्रदत्तानि कानिचन पदानि पठामः। द ई दी, दीपः। ध ई धी, धीवरः। ब ई बी, बीजम्। व ई
वी वीणा। तथैव नीलः नीडः मीनः कीटः पीतः वीथी। मित्राणि, अस्मिन् पाठे वयम् इकारयुक्तानां तथा च ईकारयुक्तानां गुणिताक्षराणां विषये ज्ञातवन्तः। अग्रिमे पाठे पुनः नूतनानां गुणिताक्षराणां विषये ज्ञास्यामः। धन्यवादः।